অথ শ্রীমদ্ ভগবদ গীতা। আজকে আমরা গীতা পাঠ করছি, শঙ্খধ্বনি হচ্ছে। ওম বসুদেবসুতং দেবং কংসচানূরমর্দনম দেবকী পরমানন্দং কৃষ্ণং বন্দে জগদ্গুরুম। ওং পার্থায় প্রতিবোধিতাম ভগবতা নারায়ণেন স্বয়ং ব্যাসেন গ্রথিতাং পুরাণং মুনিনা মধ্যে মহাভারতম। অদ্বৈতামৃতবর্ষিণীং ভগবতী অষ্টাদশাধ্যায়িনীং অম্ব তমমনুসন্ধাদামি ভগবদ্গীতে ভবদ্দেশিনীম। ওম বসুদেবসুতং দেবং কংসচানূরমর্দনং দেবকী পরমানন্দং কৃষ্ণং বন্দে জগদ্গুরুম। অথ প্রথমোধ্যায়ঃ শ্রীমদ্ভগবদ্গীতা। অথ প্রথমোধ্যায়ঃ অর্জুন বিষাদযোগ। ধৃতরাষ্ট্রোবাচ ধর্মক্ষেত্রে কুরুক্ষেত্রে সমবেতাযুজোৎসবः মামকা পাণ্ডবাশ্চৈব কিমকুর্বত সঞ্জয়। সঞ্জয়োবাচ দৃष्ट्वा तु पाण्डवानीकं गूढं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनमब्रवीत् पश्यैतान् पाण्डुपुत्राणाम् आचार्यं महतीं च मुं बुढं द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि जुजुधनो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधमनुश्च विक्रान्त उत्तमश्चार्यवीर्यवान् सौभद्र द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाजे तन्निबोधो द्विजोत्तमो नायका मम सैन्यस्य संगर्थं तं ब्रवीमि ते। भवान् भीष्मकर्णस्य कृपश्च समितिञ्जयः अश्वत्थामा विकर्णस्य सौमदत्ति जयद्रथः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहारोणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरस्कृतं पर्याप्तं तिदमे देशं बलं भीष्माभिरस्कृतम् अयनेषु च सर्वेषु यथाभागम् अवस्थिता भीष्मेवाभिरस्कन्तु भवन्तः सर्व एव हि। तस्य स जननं हर्षं कुरुविद्ध पितामह सिंहनादं विनद्दच्चै शङ्खं दध्नौ पृथक् प्रतापवान्। ततो शङ्खश्च भेदश्च पनबानकगोमुखाः सहसैवाभ्यस्यन्यस्त सशब्दस्तु मूलोऽभवत्। ततो शतैर्हयैर्युद्धे महती सन्नने स्थितौ माधवो पाण्डवश्चैव दिव्यौ संज्ञौ प्रदध्नतुः पञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पण्ड्रौ दध्नौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिर नकुलो सहदेवश्च सुघोषो मुनिपुष्पकौ काश्यपश्च परमेशश्च विकण्डी च महारथाः धृष्टद्युम्नो विराटश्च सात्विकश्च पराजिता द्रौपद्रो द्रौपदेयश्च सौभद्रो पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दध्नौ पृथक् पृथक् सघोषो धृतराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो अभ्युदादयम्। अत्रो व्यवस्थितं दृष्ट्वा धातृराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्धमपाण्डवः ऋषिकेशं तथा वाक्यं मृतमाह महीपते। अर्जुनोवाच सेनरो उभयो मध्ये रथं स्थापय मेच्युत यावत्तेता निरीक्षेऽहं
युद्धकामवस्थितान् कैर्मया सहजोद्धवं अस्मिन् रणसमुद्यमे ज्योत्स्नमाना अवस्केयं सो एते अत्र समागताः धास्त्ररन्नस्य दुर्बुद्धे युद्धे प्रियचिकित्सवः एवमुक्ता संजुवाच एवमुक्ता ऋषिकेश गुडाकेशेन भारत सेनरो उभयो मध्ये स्थापयित्वा रथोत्तमः भीष्मद्रोण प्रमुखत सर्वेषां च महिष्कृतम् उवाच पश्यपर्तयितन् समवेतान् कुरुनिति तत्र पश्चात् स्थितान् पार्थन् पितृनथो पितामहान् आचार्यम् अतुलं भातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् श्रुतेश्चैव सेनरो उभयोरपि तान् समिष्क शकौन्तेय सर्वान् बन्धुनवस्थितान् कृपया परयाविष्टो विषीदन्तम् अब्रवीत् अर्जुनोवाच दृष्टिमान् सजनान् कृष्ण जुजुत्सुन् समवस्थितान् छिदन्ति मम गात्राणि मुखं च परिशोष्यति वेपथुश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसृते हस्तात् तक्चैव परिदार्जते न च शक्नो अवस्थातुं भ्रमो अतीव मे मनः निमित्तानि च पश्यामि विपरीतानि केशवं न च स्नेह अनुपश्यामि हत्वा सजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्येन गोविन्द किं भोगैर्जीवितेन वा तेषामर्थे काङ्क्षितं नु राज्यं भोगः सुखानि च तयमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पौत्रा तथैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नोतोऽपि मधुसूदनम् अपि त्रैलोक्यराजस्य हेतुः किं नु मही कृते निहत धृतराष्ट्राणां न कप्येति सज्जनार्दनं पापमेवाश्रयेदस्मात् हत्वैतान्न तदायिनः तस्मात् नाहं वयं हन्तु धातृराष्ट्रं सबान्धवान् सजनं हि कथं हत्वा सुखिनो श्याममाधवं यद्यपेते न पश्यामि लोपोपहयेत चेतसः कुलक्षयकृतं दोषं मित्रदोहे च पातकम् कथं न ज्ञेयस्माभिः पापदस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दनं कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मम् अभिभवतु तम् अधर्मात् अभिभव्यात् कृष्णं प्रदुष्यन्ति कुलस्त्रियः त्रिषु दृष्ट्या शुभाज्ञेयं जायते वर्णशङ्कर शङ्करो नरकावैव कुलघ्नानं कुलस्य च पतन्ति पितरो धीशं लुप्तपिण्डो तदक्रियाः दोषैरेतै कुलघ्नानं वर्णशङ्करकारैः उत्सदन्ते जातिधर्मा कुलधर्माश्च शाश्वता उत्सन्नो कुलधर्म्याणां मनुष्याणां जनार्दन नरके नियतो वासो भवतीतमुःश्रमम् अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं सज्जनमुद्यता यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयोः धातृराष्ट्रं रणे हन्तुं स्तन्निष्केमतरं भवेत् संजुवाच एवमुक्तार्जुनो शङ्खे रथोपस्थोपाविशत् विसृजं सचरं पापं शोकं संविघ्नमानसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। अथो द्वितीयोऽध्यायः सांख्ययोग संजुवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेस्कनं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनं श्रीभगवानुवाच कुतस्थकस्मलोमेदं विषमे समुपस्थितम् अनार्जं जुष्टमो सर्गम् अकृत्रिं करमर्जुनं क्लव्यं मास्मगमः पार्थ नैतत्तजुपपद्यते शूद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप
अर्जुनुवाच कथं भीष्महं शङ्खे द्रोणं च मधुसूदनम् इषुभिः प्रतिजत्स्वामी पूजाः वरिसूदनं गुरून् हत्या हि महानुभावं श्रियभस्कमपि यलोके हत्यार्थकामास्तु गुरूनिहैव भुञ्ज्य भोगान् रुधिरप्रदेगिधान् न चैतद्विद्मो कतरन्न गरीय यद्वा जयेम यदि वा न जयेयु याने जाने वहत्या न जिजीविषामं स्त्यवस्थिता प्रमुखे धातृराष्ट्राः कार्पण्यदोषापहतस्वभावं पिच्छामितं धर्मसङ्मूढचेताः यच्चेय सन्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं सदिमं तं प्रपन्नं न हि प्रपश्यामि ममानुपपद्वात् जुत्सुको उत्शोषणमिन्द्रियाणाम् अव्याप्य भूमा वशपत्नविद्धं राज्यं सुराना अपि चातिपत्तं संयुवाचम् एवमुक्ता ऋषिकेश गुडाकेश परं तपः न जत्सम् इति गोविन्दं तुक्ष्णातुस्निबहुवहं संयुवाचम् तमुवाच ऋषिकेश प्रहसन्निव भारत सेनरो उभयो मध्ये विषीदन्तम् इदं वचं श्रीभगवानुवाचम् अशोच सन्नशोचस्तं प्रज्ञावादश्च भाषसे गतासु न गतासुंश्च नानुशोचन्ति पण्डिताः न ते बाहु जातु नस्तं न तं नेमे जनाधिपाः न चैव न भविष्याम सर्वे वयमतो परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं तथा तथा देहान्तरो प्राप्तिस्तत्र धीर न मुह्यति मात्रा स्पर्शन्तु कौन्तेय शीतोष्ण सुखदुःखदाः आगमापायना नित्यं तं तितिक्षस्व भारतम् यं हि नो व्यर्थयन्ते पुरुषं पुरुषोर्षव समो दुःख सुखं धीरं सो अमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयरोऽपि दृष्ट्यन्तस्तनयस्तत्तदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशयम् अव्ययस्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसुक्ता शरीरिणः अनाशीन अप्रमेयस्य तस्माद्युञ्जस्य भारतम् जयनं भेत्ति हन्तारं जयश्चन्नं मन्यते हतम् उभौ तौ नो विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवितवा न भूः अजो नित्यः शाश्वतोऽयं पुराणं न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं यो येनं अजमव्ययं कथं सोः पुरुषो पार्थो कङ्घातो यतिहन्तिकम् वशांसि जीर्णानि यथा विहाय नम्बानि गृह्णोति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैदं क्लेदयन्तापो न शोषयति मारुतः अच्छेद्यो अयमोदाज्यो अक्लेद्यो अश्वस्य एव च नित्यः सर्वगतः स्थाणु अचलयं सनातनः अव्यक्त अयमचिन्तो अयमी कार्यो अयमच्युते तस्माद्देवं विदित्वैनं नानुशोचोतिमर्हसि अथो चैनं नित्यजातं नित्यं वामन्नसेमृतं तथापि तं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्ये अर्थे न तं शोचितुमर्हसि अव्यक्तादीनि भूतानि वक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चन्नः आश्चर्यवच्चैमन्यः शृणोति श्रुत्वापेनं
वेदन चैव कश्चित् देहि नित्यम् अबोद्धेयं देहे सर्वस्व भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि साधर्मम् अपि चावेक्षं न विकम्पितुमर्हसि धर्माधियुद्धस्यन्यत्र क्षत्रियस्य न विद्यते यदिच्छया चपोपन्नं सर्गदारम् अपावृतं सुखिनो क्षत्रिया पार्थो लभन्ते युद्धमीदृशम् अथो चेत्तमिमं धर्मं संग्रामं नो करिष्यसि ततो सधर्मं कृत्तिं च कृत्वा पापम् अपाप्स्यसि अकृत्तिं चापि भूतानि कथयिष्यन्ति तमव्ययं सम्भावितस्य चाकीर्तिम् अमरनादतिरिच्यते भयाद्रणात् उपरतं मत्सन्ते तं महारथाः तेषां च तं बहुमतो भूत्वा जाशुशिलाघवम् अवच्चवादांश्च बहून् वदिष्यन्ति तवाहृताः निर्द्वन्द्वस्तव सामर्थ्यं ततो दुःखतरं न किम् हतो वा प्राप्स्यसि सर्गो जित्वा वा भोक्ष्यसे मयिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखे दुःखे समे कृत्वा लाभलाभौ जयाजयौ ततो युद्धाय युञ्जस्स नैव प्रापम् अपाप्स्यसि एषा ते अविहितः संख्ये बुद्धियोगे त्रिमां शृणु बुद्धयुक्तो या पार्थो कर्मबन्धन प्रहास्यसि निहाभिक्रमणासोऽस्ति प्रस्तवायो न विद्यते स्वल्पमप्यस्य धर्मस्रो त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन बहुशाखा अनन्तश्च बुद्धो यो व्यवसायिनम् जामिमं पुष्पितं वाचं प्रपद्यन्ति विपश्चितः वेदवातारतः पार्थो नन्नदस्तीति वादिनः कामात्मनः सर्गपरा जन्मकर्म फलप्रदं क्रियाविशेषबहुलं भोगैश्चर्यं गतिं प्रतिं भोगैश्चर्यपृथक्मानं तया परिहृतचेतसां व्यवसायात्मिका बुद्धि समाधौ नो विधीयते स्त्रैगुण्य विषया वेदा नैस्त्रैगुण्य भवार्जुनं निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगस्खेमो आत्मवान् जवानाथ उदयपाने सर्वतो सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्रह्मणस्य विजानतम् कर्मण्यवाधिकारस्ते मा फलेषु कदाचनं मा कर्मफलहेतुर्भूमा ते सङ्ग अस्तकर्मणि योगस्थ कुरु कर्म्याणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्धौ समो भूत्वा सोमत्तं योगो उच्यते दुरेण झवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् इच्छ कृपणा फलहेतव बुद्धियुक्तो यातिहो उभेषु कृतदुष्कृते तस्माद् योगाय युञ्जस्स योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तपदं गच्छात न वयं यदा ते मोहकोलीलं बुद्धिर्व्यतितरिष्यसि तदा गत्यासि निर्वेदं श्रुतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्याते ये यदा शाश्वती निश्चला समाधा अचला बुद्धि तया योगम् अपाप्स्यसि अर्जुनुवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितोऽधि किं प्रवासेत किमासेत व्रजेत किं श्रीभगवानुवाच प्रजोहादि यदा कामन् सर्वन् पार्थो मनोगतन् आत्मन्येवात्मनः तुष्ट स्थितप्रज्ञस्तदुच्यते दुःखेषु विघ्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितो धीमुनिरुच्यते य सर्वत्रान् अभिषेयं तत्प्राप्यो शुभाशुभं नाभिनन्दति न देष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं गुरुमो अङ्गानि सर्वशः
इंद्रियाणि इंद्रियार्थेभ्यो तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसोवर्जं रसोपश्यं परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इंद्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तो आशितमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंस संगस्तेषु उपजायते संगात् संजायते कामः कामात् क्रोधा अभिजायते क्रोधाद् भवति संमोहः संमोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागदेशैर्बुजिस्तैस्तु विषया इन्द्रियैश्चरन् आत्मवश्यै विधे आत्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्य उपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरजुगतस्य न चाजुगतस्य भावना न चाभावयतः शान्ति अशान्तस्य कुतो सुखम् इन्द्रियाणां हि चरतां जन्मनो अनुविधीयते तदस्य हरति प्रज्ञं वायुनम्बोमिवाम्भसि तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इंद्रियाणि इंद्रियार्थेभ्यो तस्य प्रज्ञा प्रतिष्ठिता जानिषा सर्वभूतानां तस्यां जागृति संयमी तस्यां जागृति भूतानि सा निशा पश्यतो मुने आपुर्जमानम् अचलं प्रतिष्ठं समुद्रमापो प्रविशन्ति यद्वत् तद्वत् कामा यत् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामुकामी विहाय कामान् य सर्वं पुमांश्चरति निष्प्रियः निर्ममो निरहङ्कारं स शान्तिम् अधिगच्छति एष ब्रह्मे स्थितिः पार्थो नैनं प्राप्यो विमुह्यति स्थितास्सन्तकालेऽपि ब्रह्मनिर्वाणम् अधिगच्छति ओम इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। अथो षष्ठोऽध्याय ध्यानयोग। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति य सन्न्यासी च योगी च न निरग्नि चाक्रियः जं सन्न्यासमिति प्राहु योगं तं विद्धि पाण्डवं न यस्सन्नो संकल्पो योगी भवति कश्चन आरुरुक्ष मुनिर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव समं कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मसनुसज्जते सर्वसंकल्पसन्न्यासी योगरूढस्तदुच्यते ऊर्ध्वरेतात्मनात्मानं आत्मानं अवसादयेत् ध्यात्मैव रज्जात्मनो बन्धु रात्मैव रिपुरात्मनः बन्धुरात्मम् आत्मनस्य येन आत्मैव आत्मना जितः अनात्मनं नस्तु शत्रुते वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहृतः शीतोष्ण सुखदुःखेषु तथा मानापमानयोः
ज्ञान विज्ञान तृप्तात्मा कूटस्थ विचितेन्द्रियाः युक्त इत्युत्तते योगी सोमलुष्टस्मकाञ्चनम् सुहृत् उत्तरोदासी मध्यस्थ देशबन्धुषु साधु सापेषु पापेषु समबुद्धि विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः एकाकी जतचितात्मा निराशीर परिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिर मानसमात्मनः नातु चित्यं नाति नीचं चैलानीजो कुशोत्तरं तत्रैकाग्रं मनः कृत्वा जतोचितेन्द्रियक्रियाः उपविश्यासने युञ्जात् योगमात्मो विशुद्धये समङ्कायो शिरोग्रीव्यं धारयो अचलं स्थिरं संप्रेक्ष्य नासिकाग्रांशं दिशश्च अवलोकयन् प्रशान्तात्मा विगतर्भिर्ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तो युक्तो आशितमत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्ति निर्व्याणपरमं मत्स्थानम् अधिगच्छति न तस्नस्तु योगोऽस्ति न चैकान्तमनमस्नुतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनं युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधश्च योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्तो इत्युच्यते सदा यथा दीपो निवातस्थो नेङ्गते सोपमाश्रिता योगिनो यतचितस्य युञ्जतो योगवात्मनः तत्र परो मते चित्तं निरुद्धं योगसेवया तत्र चैवात्मनात्मानं पश्चात् मान्यं आत्मनि तुष्यति सुखमत्तम अन्तिकं जद्बुद्धो ग्राह्यम् अतीन्द्रियं वेत्ति तत्र न चैवायं स्थिरश्चलति तत्ततः जं लब्धा च परं लाभं मन्यते नाधिकं ततो यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्वा दुःखसंयोगं वियोगं योगसंगितं स निश्चयेन योद्धव्यं योगोरन्विन्नचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् मनोशैवेन्द्रियं ग्रामं विनियम्य समन्ततः शनैः शनैरुपमेतत् बुद्धा धृतिगृहीतया आत्मसंस्थं मनो कृत्वा न किञ्चिदपि विचिन्तयेत् यतो जातो निश्चरोति मनश्चञ्चलमस्थिरं ततस्ततो नियमैतत् आत्मन्येव वशं नयेत् प्रशान्तो मनसो ह्येनं योगिनं सुखमुत्तमम् उपैति सन्तराजसं ब्रह्मभूतत्वकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकाल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमाश्नुते सर्वभूतस्थूलात्मानं सर्वभूतानि चात्मनि ईक्षते युगयुगदात्मा सर्वत्र समदर्शनम् जो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्वाहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितो यो मां भजत्येकमवस्थितः सर्वथा वर्तमाने अपि स योगी मयि वर्तते
आत्मोपमेन सर्वत्र समं पश्यति योऽर्जुनं सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तो साम्येन मधुसूदनम् एतस्वाहं न पश्यामि चञ्चलात् स्थितिं स्थिरम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दिरम् तस्वाहं निग्रहं मन्ये वायुरिव सुदुष्करं। श्रीभगवानुवाच असंशयो महाबाहो मनो दुर्निग्रहोचलम् अभ्यासेन तु कौन्तेय वैराग्येन च गीयते असंयतात्मना योगं दुष्प्राप्य इति मे मतिः वस्वात्मना तु यतता शक्नोम् आप्नु उपात्मतः। अर्जुन उवाच अजोति श्रद्धयोपेतो योगश्चलति मानसः अप्राप्यो योगसंसिद्धिं कां गतिं कृष्ण गच्छति क्वचिन्नो भयविभ्रष्टो छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपथि एतन्मे संशयो कृष्ण चित्तोमर्हसशेषतः तदन्य संशयोस्सासो छित्त्वा न उपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकं अनुषित्वा शाश्वती समाः शुचिनां श्रीमतां गेः योगभ्रष्ट अभिजायते अथवा योगिनामेव कुले भवति धीमतान् एतद्धि दुर्लभं तरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतो ते च ततो भुवो संसिद्धौ कुरु नन्दनं पूर्वाभ्यासेन तेनैव ह्रियते झवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्म्याति वर्तते प्रयत्नाद् यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्मसंसिद्धि ततो जाति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्यश्च मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुनं योगिनामपि सर्वेषां मद्गते अन्तरात्मनां श्रद्धवान् भजते यो मां स मे युक्तो तमो मताः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ध्यानयोगो नाम षष्ठोऽध्यायः। अथो द्वादशोऽध्याय भक्तियोग। अर्जुन उवाच एवं सततयुक्ता ये भक्तस्तं पर्युपासते ये चाप्यस्करमो व्यक्तं तेषां के योगवित्तमा। श्रीभगवानुवाच मय्यवेशो मनो ये मं नित्ययुक्ता उपासते श्रद्धया परयोपेतस्ते मे युक्ततमामताः ये तमस्करमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तयञ्च कूटस्थम् अचलं ध्रुवं संनियमेन्द्रियं ग्रामं सर्वत्र समबुद्धयो ते प्राप्नुवन्ति मामेव सर्वभूतो हि ते रता क्लेशोऽधिकतरो तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहर्बद्भिरवेप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मं ध्यायन्त उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि न चिरात् पार्थो मया वेशितचेतसां मय्येव मनयाधस्य मयि बुद्धिं निवेशय निवसिष्योऽसि मय्येव अत ऊर्ध्वं न संशयो
अतो चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छप्तुं धनञ्जयम् अभ्यासेऽप्यसमर्थोऽसि मत्कर्मो परमो भवम् मदर्थम् अपि च कर्म्याणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतवप्यशक्तोऽसि कर्तुमतयोगमाश्रिताः सर्वकर्मफलत्यागं ततः कुरु यतात्मवम् श्रेयो हि ज्ञानमभ्यस्यात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागं त्यागाच्छन्ति अनन्तरम् अद्रेष्टा सर्वभूतानां मैत्र्यः करुण एव च निर्ममो निरहङ्कारो समो दुःखो सुखस्कमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयो मर्जार्पित मनोबुद्धि जमद्भक्तो समे प्रियः यस्मान्नो दिजते लोका लोकान्नो दिजते च हर्षमर्षो भयोद्वेगै युक्तो स च मे प्रियः अनपेक्ष शुचिदक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी जमद्भक्तो समे प्रियः जो न हृष्यति न देष्टि न शोचोति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् स च मे प्रियः समो शत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुखदुःखेषु समो सङ्गविवर्जितः स्तुल्यनिन्दास्तुति मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमोति भक्तिमान् मे प्रिय नरः ये तु धर्मामितमिदं जतक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तास्ते अतिममे प्रियाः। ओम इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। अथो पंचदशोऽध्यायः पुरुषोत्तमो योग। श्रीभगवानुवाच ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुराव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स्ववेदवित् अधश्चोर्ध्वं पश्रिता तस्य शाखा गुणप्रविद्धा विषयप्रबालम् अधश्च मूलान्ननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येहं तथोपलभते नन्तो न चादिन्न न च सम्प्रतिष्ठा अश्वत्थमेनं सुविमूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूवो तमेव चद्दं पुरुषं प्रपद्ये जतः प्रवृत्ति पश्रिता पुराणी निर्माणमोहोजितसङ्गदोषा अध्वात्तनीत्वा विनिर्वित्तकामहं द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्तमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्क न पावकः यद्गत्या न निवर्तन्ते तद्धामो परमं मम ममैवांशो जीवलोके जीवभूत सनातनः मनोषष्ठेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्नुत्क्रमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानु उपसेवते उत्क्रमन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चिन्नं पश्वात्मानं नवस्थितं यतोतो हव्यकृतात्मानं
नैन्यं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रम् असि यच्चग्नयो तत्तेजो विद्धि मामकम् गमाविश्य च भूतानि धारयामो मोजसा पुष्वामि चोदशिः सर्वा सोमभूत्वा रसात्मकम् अहं वैश्वानरो भूत्वा प्राणिनां देहोमाश्रिताः पानपानो समो युक्तं पचम् अन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमोपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद् वेदविदेह चाहम् दाविमो पुरुषो लोके स्करो चाक्षर एव च स्करो सर्वाणि भूतानि कूटस्थ अक्षर उच्यते उत्तमो पुरुषस्तन्य परमात्मेतुदारितः यो लोकत्रयमाविश्य बिभर्तव्यमीश्वर तस्मात् स्करमतीतोऽहम् अक्षरादोऽपि चोक्तमो अतोऽसि लोके वेदे च प्रथितो पुरुषोत्तमोः युमामेमसङ्गमूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तमया नघ एतद्बुद्धा बुद्धिमानस्वात् कृतश्च भारत ओम तत्सदिति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। गीता महत्व आंशिकভাবে পড়ে দিচ্ছি। গীতা পাঠের শেষে অল্প গীতা মাহাত্ম্য একটু পড়তে হয়, 2-4টি শ্লোক পড়ে দিচ্ছি। শ্রী শ্রী গীতা মাহাত্ম্যম। ওং নমো ভগবতে বাসুদেবায়। ধরোবাচ ভগবান পরমেশানাম ভক্তিরব্যপচারিণীম প্রারব্ধং ভুঞ্জমানস্য कथं भवति हे प्रभो। श्री विष्णुरुवाच प्रारब्धं भुञ्जमानो हि गीताभ्यो रसतो सदा स मुक्तो स सुखी लोके कर्मणा नोपलिप्यते महापातति पापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति ललिनी दलमुम्बत् गीताया पुस्तकं यत्र यत्र पठः प्रपद्यते तत्र सर्वाणि तीर्थानि प्रयागादीनि यत्र वै सर्वे देवाश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका बापी नारदो ऊर्ध्वपार्षदैः सहायो जयते शीघ्रं यत्र गीता प्रवर्तते तत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्रार्थो निश्चयत्यं पृथ्वी निवसानि सदैव हि गीताश्रेयोऽहं तिष्ठामि गीता मे चोत्तमं गृहं गीताज्ञानम् उपाश्रित्य स्त्रीन् लोकान् पालयामहं गीता मे परमा विद्या ब्रह्मरूपा न संश्रयोः अर्धमात्रा स्खरा नित्यं सानि वाचपदाधिका चिदानन्देन कृष्णेन प्रक्तोषो मुखतोऽर्जुनं वेदत्रयी परानन्दा तथ्यार्थो ज्ञानसंयुक्ताः ज्येष्ठो दशो जपेन्नित्यं नरो निश्चलयो मानसः ज्ञानसिद्ध्यां सलभेत् ततो जाति परं पदं पटे समर्थः सम्पूर्णेन ततो अर्धं पाठमाचरेत्
तदा गदान्नजं पुण्यं लभते नात्र संशयोः त्रिभागं पठमानस्य नस्तु गङ्गास्नानफलं लभेत् षोडशं जपमानस्तु सोमयोगो फलं लभेत् एकाधायस्तु यो नित्यं पठते भक्तिसंयुक्तः रुद्रलोकोकमाप्नोति गमो भूत्वा वशे चिरम् अध्यायं श्लोकपदं वा नित्यं यो पठते नरः सजाति नरतं यावत् मन्वन्तरं वसुन्धरे गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं त्रिणेकं तद्धं सश्लोकानां जो पठेन्नरः चन्द्रलोको कर्मवाप्नोति वर्षाणा अजुतं ध्रुवं गीतापाठसमायुक्तं मृतो मनुशतं व्रजेत् गीताभ्यासेन पुनः कृत्वा लभते मुक्तिमोद्युतं गीते तु चारसंयुक्तो म्रियमाणो गतिं लभेत् गीतार्थं श्रवणासक्तं महापापोऽयुतोऽपि वा वैकुण्ठसमवाप्नोति विष्णुना सह मोदते गीतार्थं ध्यायते नित्यं कृत्वा कर्मणि भूरिशः जीवन्मुक्तसविज्ञेय देहान्ते परमं पदं गीतामाश्रितं बहवो भूभुजो जनकादयो निर्धुतो कल्मषः लोके गीता याता परं पदं गीतायाः पठनं कृत्वा महात्मां नैव वा पठेत् वृथा पाठो भवेत् तस्य श्रम एव उदाहृतम् एतन्यात्मा संयुक्तं गीताभ्यासं करोति च स यत् फलमाप्नोति दुर्लभं गतिमाप्नुयात् श्रुतोवाचं महात्मं मेदत् गीतायां मया प्रोक्तं सनातनं गीतान्ते च पठेत् यद्वत् यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणोक्तं श्री गीतामाहात्म्यं समाप्तम्। ॐ वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरि ओम। श्री राम कृष्ण अर्पणमस्तु। जय श्री गुरु महाराज जी की जय। जय महामाय की जय। जय स्वामी जी महाराज जी की जय। जय गंगा माय की जय। जय भगवान श्री कृष्ण देव की जय।